सर्वभूतेषु लज्जारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा।